भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य विंशः पाठः। विंशः अकारान्तः पुल्लिङ्गः विंशशब्दः, प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः, प्रथमा विभक्तिः एकवचनं। विंशः विशेषणं, पाठः विशेष्यः। विंशतेः पूरणः विंशः। 20वां पाठ। राजार्थिनां भेकानां। राजार्थिनां नकारान्तः पुल्लिङ्गः राजार्थिन् शब्दः, षष्ठी विभक्तिः बहुवचनं। भेकानाम् अकारान्तः पुल्लिङ्गः भेकशब्दः, षष्ठी विभक्तिः बहुवचनं। राजार्थिनां विशेषणं, भेकानां विशेष्यः। राजानम् अर्थितुं शीलम् अस्य इति राजार्थी तेषां राजार्थिनां। राजा को चाहने वाले मेंढक। कस्मिंश्चित् कासारे न्यवसन् बहवो भेकाः। कस्मिंश्चित् अव्ययः, कासारे अकारान्तः पुल्लिङ्गः कासार शब्दः, सप्तमी विभक्तिः एकवचनं। न्यवसन् निपूर्वक वसनिवास्य धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। बहवः उकारान्तः पुल्लिङ्गः बहुशब्दः, प्रथमा विभक्तिः बहुवचनं। भेकाः अकारान्तः पुल्लिङ्गः भेकशब्दः, प्रथमा विभक्तिः बहुवचनं। कस्मिंश्चित् विशेषणं, कासारे विशेष्यः। बहवः विशेषणं, भेकाः विशेष्यः। किसी तालाब में बहुत सारे मेंढक रहे। तेषु केचिदासन् स्थूला अपरे च लघवः। तेषु सर्वनाम पुल्लिङ्ग तत्शब्दः, सप्तमी विभक्तिः बहुवचनं। केचित् अव्ययः, आसन् असभुवि धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। स्थूलाः अकारान्तः पुल्लिङ्गः स्थूलशब्दः, प्रथमा विभक्तिः बहुवचनं। अपरे सर्वनाम पुल्लिङ्ग अपरशब्दः, प्रथमा विभक्तिः बहुवचनं। च अव्ययः, लघवः उकारान्तः पुल्लिङ्गः लघुशब्दः, प्रथमा विभक्तिः बहुवचनं। केचित् विशेषणं, स्थूलाः विशेष्यः। अपरे विशेषणं, लघवः विशेष्यः। उनमें कुछ मोटे और कुछ छोटे थे। अथ कदाचित् समेत्य ते सर्वे मिथो मन्त्रयन्त। अथ अव्ययः, कदाचित् अव्ययः, समेत्य अव्ययः, ते सर्वनाम पुल्लिङ्ग तत्शब्दः, प्रथमा विभक्तिः बहुवचनं। सर्वे सर्वनाम पुल्लिङ्ग सर्वशब्दः, प्रथमा विभक्तिः बहुवचनं। मिथः अव्ययः, अमन्त्रयन्त मत्रिगुप्त परिभाषणे धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। किसी समय वे सब मिलकर एक दूसरे से मंत्रणा किए। नैतद्युक्तं यद्वयं स्वैरम् इतस्ततः चरामः यथेष्टं च व्यवहारामः। न अव्ययः एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः, प्रथमा विभक्तिः एकवचनं। युक्तम् अकारान्तः नपुंसकलिङ्ग युक्तशब्दः, प्रथमा विभक्तिः एकवचनं। यत् अव्ययः, वयं सर्वनाम अस्मत् शब्दः, प्रथमा विभक्तिः बहुवचनं। स्वैरम् अव्ययः, इतस्ततः अव्ययः, चरामः। चरगतौ धातुः लट्लकार उत्तमपुरुषः बहुवचनं। यथेष्टम् अव्ययः, च अव्ययः, व्यवहारामः। वि अवपूर्वक हरि हरणे धातुः लट्लकार उत्तमपुरुषः बहुवचनं। यह युक्त नहीं कि हम सब स्वच्छंद इधर उधर घूमते हैं और यथेष्ट व्यवहार करते हैं। उक्तम च कहा भी गया है। स्वैराचारेण जीवानां न शुभागतिरीक्षिता निग्रहेणेन्द्रियाणां तु निश्चिता परमागतिः। स्वैः अकारान्तः पुल्लिङ्गः स्वशब्दः, तृतीया विभक्तिः बहुवचनं। आचारेण अकारान्तः पुल्लिङ्गः आचारशब्दः, तृतीया विभक्तिः एकवचनं। जीवानाम् अकारान्तः पुल्लिङ्गः जीवशब्दः, षष्ठी विभक्तिः बहुवचनं। न अव्ययः, शुभा आकारान्तः स्त्रीलिङ्गः शुभा शब्दः, प्रथमा विभक्तिः एकवचनं। गतिः इकारान्तः स्त्रीलिङ्गः गतिशब्दः, प्रथमा विभक्तिः एकवचनं। ईक्षिता आकारान्तः स्त्रीलिङ्गः ईक्षिता शब्दः, प्रथमा विभक्तिः एकवचनं। निग्रहेण अकारान्तः पुल्लिङ्गः निग्रह शब्दः, तृतीया विभक्तिः एकवचनं। इन्द्रियाणाम् अकारान्तः पुल्लिङ्गः इन्द्रियशब्दः, षष्ठी विभक्तिः बहुवचनं। तु अव्ययः निश्चिता
आकारान्तः स्त्रीलिङ्गः निश्चिता शब्दः प्रथमा विभक्तिः एकवचनं परमा। आकारान्तः स्त्रीलिङ्गः परमा शब्दः प्रथमा विभक्तिः एकवचनं गतिः। इकारान्तः स्त्रीलिङ्गः गतिशब्दः प्रथमा विभक्तिः एकवचनं। शुभा विशेषणं गतिः विशेष्यः। निश्चिता परमा विशेषणे गतिः विशेष्यः। जीवों के स्वच्छंद आचरण से शुभ गति नहीं दिखती है। इंद्रियों के निग्रह से तो निश्चित परम गति है। तस्माद्यद्यस्माकं कोऽपि स्वामी भवेत् तर्हि समीचीनं स्यात्। तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनं। यदि अव्ययः अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं। कः सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः स्वामी नकारान्तः पुल्लिंगः स्वामिन् शब्दः प्रथमा विभक्तिः एकवचनं। भवेत् भूसत्तायां धातुः विधिलिङ्ग् लकार प्रथमपुरुषः एकवचनं। तर्हि अव्ययः समीचीनम् अकारान्तः नपुंसकलिंग समीचीन शब्दः प्रथमा विभक्तिः एकवचनं। स्यात् असभुवि धातुः विधिलिङ्ग् लकार प्रथमपुरुषः एकवचनं। कः विशेषणम स्वामी विशेष्यः। उसीलिए यदि हमारा कोई स्वामी होवे तो अच्छा हो। वयं वर्तिष्यामहे तस्य तंत्रेण। वयं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः बहुवचनं वर्तिष्यामहे। वृतुवर्तने धातुः लृट् लकार उत्तमपुरुषः बहुवचनं। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। तंत्रेण अकारान्तः पुल्लिंगः तंत्रशब्दः तृतीया विभक्तिः एकवचनं। हम सब उसके तंत्र से चलेंगे। स च अस्मान् उन्मार्गान् निवार्य सन्मार्गे प्रेरयिष्यति इति। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः अस्मान् सर्वनाम अस्मत् शब्दः द्वितीया विभक्तिः बहुवचनं। उन्मार्गात् अकारान्तः पुल्लिंगः उन्मार्ग शब्दः पंचमी विभक्तिः एकवचनं। निवार्य अव्ययः सन्मार्गे अकारान्तः पुल्लिंगः सन्मार्ग शब्दः सप्तमी विभक्तिः एकवचनं। प्रेरयिष्यति प्रपूरक ईरक्षेपे धातुः लृट् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः। उत्क्रान्तः मार्गात् उन्मार्गः तस्मात् उन्मार्गात्। सच्चासो मार्गश्च सन्मार्गः तस्मिन् सन्मार्गे। और वह हमें कुमार्ग से हटाकर सन्मार्ग में प्रेरित करेगा ऐसा। ततस्तैर्दर्दुरैः प्रार्थितो भगवान विष्णुः। ततः अव्ययः तैः सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः बहुवचनं। दर्दुरैः अकारान्तः पुल्लिंगः दर्दुर शब्दः तृतीया विभक्तिः बहुवचनं। प्रार्थितः अकारान्तः पुल्लिंगः प्रार्थित शब्दः प्रथमा विभक्तिः एकवचनं। भगवान तकारान्तः पुल्लिंगः भगवत् शब्दः प्रथमा विभक्तिः एकवचनं। विष्णुः उकारान्तः पुल्लिंगः विष्णु शब्दः प्रथमा विभक्तिः एकवचनं। तैः विशेषणं दर्दुरैः विशेष्यः। प्रार्थितः भगवान विशेषणे विष्णु विशेष्यः। उसके बाद उन मेंढकों ने भगवान विष्णु से प्रार्थना की। भो परमेश्वर कमपि राजानं प्रेषय यह अस्माकं हिताय भवेदिति। भोः अव्ययः परमेश्वर अकारान्तः पुल्लिंगः परमेश्वर शब्दः संबोधन प्रथमा विभक्तिः एकवचनं। कम सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः राजानं नकारान्तः पुल्लिंगः राजन् शब्दः द्वितीया विभक्तिः एकवचनं। प्रेषय प्रेषरी गतौ धातुः लोट् लकार मध्यमपुरुषः एकवचनं। यह सर्वनाम पुल्लिंग यत् शब्दः प्रथमा विभक्तिः एकवचनम्। अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं। हिताय अकारान्तः पुल्लिंगः हित शब्दः चतुर्थी विभक्तिः एकवचनं। भवेत् भूसत्तायां धातुः विधिलिङ्ग् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः। कम विशेषणम राजानम विशेष्यः। हे परमेश्वर किसी राजा को भेजो जो हमारे हित के लिए हो। तेषां प्रार्थनाम् अंगीकृत्य
श्रीहरिर्दारुखण्डमेकं वियतोपातयत् तस्मिंस्तडागे। तेषां सर्वनामपुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं, प्रार्थनाम् आकारान्तः स्त्रीलिङ्गः, प्रार्थनाशब्दः द्वितीया विभक्तिः एकवचनं, अङ्गीकृत्य अव्ययः श्रीहरिः इकारान्तः पुल्लिङ्गः, श्रीहरिशब्दः प्रथमा विभक्तिः एकवचनं, दारुखण्डम् अकारान्तः पुल्लिङ्गः, दारुखण्डशब्दः द्वितीया विभक्तिः एकवचनं, एकं सर्वनामपुल्लिङ्ग एकशब्दः द्वितीया विभक्तिः एकवचनं, वियतः तकारान्तः नपुंसकलिङ्ग वियत् शब्दः पंचमी विभक्तिः एकवचनम्, अपातयत् पत्रलिगतौ धातुः निजन्त लङ् लकार प्रथमपुरुषः एकवचनं, तस्मिन् सर्वनामपुल्लिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं, तडागे अकारान्तः पुल्लिङ्गः तडागशब्दः सप्तमी विभक्तिः एकवचनम्। एकं विशेषणं दारुखण्डं विशेष्यः, तस्मिन् विशेषणं तडागे विशेष्यः। दारुणः खण्डः दारुखण्डः तं दारुखण्डम्। उनके प्रार्थना को स्वीकार करके श्रीहरि एक लकड़ी के टुकड़े को आकाश से उस तालाब में फेंका। तस्मिन् पतिते संजातो महान आघातः। तस्मिन् सर्वनाम पुल्लिंग तत्शब्दः सप्तमी विभक्तिः एकवचनं, पतिते अकारान्तः पुल्लिङ्गः पतितशब्दः सप्तमी विभक्तिः एकवचनं, संज्ञातः अकारान्तः पुल्लिङ्गः संज्ञातशब्दः सप्तमी प्रथमा विभक्तिः एकवचनं, महान् तकारान्तः पुल्लिङ्गः महत् शब्दः प्रथमा विभक्तिः एकवचनं, आघातः अकारान्तः पुल्लिङ्गः आघातशब्दः प्रथमा विभक्तिः एकवचनं। तस्मिन् विशेषणं पतिते विशेष्यः। संज्ञातः महान् विशेषणे आघातः विशेष्यः। उसके गिरने पर महान आघात हुआ। उत्फालितं च समन्तात् जलम्। उत्फालितम् अकारान्तः नपुंसकलिङ्ग उत्फालित शब्दः प्रथमा विभक्तिः एकवचनं, च अव्ययः समन्तात् अव्ययः, जलम् अकारान्तः नपुंसकलिङ्ग जलशब्दः प्रथमा विभक्तिः एकवचनं। और चारों ओर जल उछला। तेन इतस्ततः कासारतटे अप्लवन्त संत्रस्ताः सर्वे मण्डूकाः। तेन सर्वनाम नपुंसकलिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं, इतस्ततः अव्ययः कासारतटे अकारान्तः नपुंसकलिङ्ग कासारतटशब्दः सप्तमी विभक्तिः एकवचनं, अप्लवन्त प्लुङ्गतौ धातुः लङ्लकार प्रथमपुरुषः बहुवचनं, संत्रस्ताः अकारान्तः पुल्लिङ्गः संत्रस्तशब्दः प्रथमा विभक्तिः बहुवचनं, सर्वे सर्वनाम पुल्लिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं, मण्डूकाः अकारान्तः पुल्लिङ्गः मण्डूकशब्दः प्रथमा विभक्तिः बहुवचनं। संत्रस्ताः सर्वे विशेषणे, मण्डूकाः विशेष्यः। कासारस्य तटं कासारतटं तस्मिन् कासारतटे। उससे भयभीत सारे मेंढक इधर उधर तालाब के तट पर कूदे। अचिरान् निश्चलो भवत् च दारुखण्डः। अचिरात् अव्ययः, निश्चलः अकारान्तः पुल्लिङ्गः निश्चलशब्दः प्रथमा विभक्तिः एकवचनं, अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं, च अव्ययः दारुखण्डः अकारान्तः पुल्लिङ्गः दारुखण्डशब्दः प्रथमा विभक्तिः एकवचनं। निश्चलः विशेषणं दारुखण्डः विशेष्यः। शीघ्र ही लकड़ी का टुकड़ा निश्चल हुआ। तदा तम राजानम उपागच्छन् शनैः शनैः ते दर्दुराः। तदा अव्ययः तम सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं, राजानम् नकारान्तः पुल्लिङ्गः राजन् शब्दः द्वितीया विभक्तिः एकवचनं, उपागच्छन् उपपूर्वक गम्लरिगतौ धातुः लङ्लकार प्रथमपुरुषः बहुवचनं, शनैः शनैः अव्ययः ते सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं, दर्दुराः अकारान्तः पुल्लिङ्गः दर्दुरशब्दः प्रथमा विभक्तिः बहुवचनं। तं विशेषणं राजानं विशेष्यः। ते विशेषणं दर्दुराः विशेष्यः। तब वे मेंढक उस राजा के पास धीरे धीरे गए। अनन्तरं तस्योपरि उत्प्लुत्य ते तत्र स्वैरम् अक्रीडन्। अनन्तरम् अव्ययः तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं, उपरि अव्ययः उत्प्लुत्य
अव्ययः ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एक बहुवचनं तत्र अव्ययः स्वैरम् अव्ययः अक्रीडन् क्रीड्रि विहारे धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। बाद में वे सब उसके ऊपर कूदकर स्वच्छंद खेले। तथापि निश्चेष्टं तम अधिपम वीक्ष्य भेकैः मंत्रितम तथा अव्ययः अपि अव्ययः निश्चेष्टम अकारान्तः पुल्लिंगः निश्चेष्ट शब्दः द्वितीया विभक्तिः एकवचनं तम सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनम् अधिपम अकारान्तः पुल्लिंगः अधिप शब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः भेकैः अकारान्तः पुल्लिंगः भेक शब्दः तृतीया विभक्तिः बहुवचनं मंत्रितम अकारान्तः नपुंसकलिंग मंत्रित शब्दः प्रथमा विभक्तिः एकवचनं निश्चेष्टम तम विशेषणे अधिपम विशेष्यः। फिर भी उस निश्चेष्ट राजा को देखकर मेंढकों के द्वारा मंत्रणा किया गया। हंत अचेतनोयम खलु राजा हंत अव्ययः अचेतनः अकारान्तः पुल्लिंगः अचेतन शब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं खलु अव्ययः राजा नकारान्तः पुल्लिंगः राजन् शब्दः प्रथमा विभक्तिः एकवचनम् अचेतनः अयं विशेषणे राजा विशेष्यः। यह राजा अचेतन है। नासावस्माकं निग्रहणायालं न अव्ययः असौ सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्तिः एकवचनम् अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं निग्रहणाय अकारान्तः नपुंसकलिंग निग्रहण शब्दः चतुर्थी विभक्तिः एकवचनम् अलम् अव्ययः। यह हमें नियंत्रित करने के लिए पर्याप्त नहीं। अस्मात् साधुतरः कार्यक्षमश्च प्रभुर्याचनीय इति। अस्मात् सर्वनाम पुल्लिंग इदं शब्दः पंचमी विभक्तिः एकवचनं साधुतरः अकारान्तः पुल्लिंगः साधुतर शब्दः प्रथमा विभक्तिः एकवचनं कार्यक्षमः अकारान्तः पुल्लिंगः कार्यक्षम शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः प्रभुः उकारान्तः पुल्लिंगः प्रभु शब्दः प्रथमा विभक्तिः एकवचनं याचनीयः अकारान्तः पुल्लिंगः याचनीय शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। साधुतरः कार्यक्षमः विशेषणे प्रभुः विशेष्यः याचनीयः विशेषणम्। इससे अच्छा और कार्य करने में समर्थ राजा मांगना चाहिए। ततः पुनरपि लक्ष्मीनायकं ते पूर्ववत् प्रार्थयन्त ततः अव्ययः पुनः अव्ययः अपि अव्ययः लक्ष्मीनायकम् अकारान्तः पुल्लिंगः लक्ष्मीनायक शब्दः द्वितीया विभक्तिः एकवचनं ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं पूर्ववत् अव्ययः प्रार्थयन्त प्रपूर्वक अर्थ उपयाच्यायां धातुः लङ्लकार प्रथमपुरुषः बहुवचनं लक्ष्म्याः नायकः लक्ष्मीनायकः तं लक्ष्मीनायकम्। उसके बाद फिर भी वे पूर्ववत विष्णु से प्रार्थना किए। तदा भगवता नारायणेन प्रेषितः क्रौञ्चः तदा अव्ययः भगवता तकारान्तः पुल्लिंगः भगवत् शब्दः तृतीया विभक्तिः एकवचनं नारायणेन अकारान्तः पुल्लिंगः नारायण शब्दः तृतीया विभक्तिः एकवचनं प्रेषितः अकारान्तः पुल्लिंगः प्रेषित शब्दः प्रथमा विभक्तिः एकवचनं क्रौञ्चः अकारान्तः पुल्लिंगः क्रौञ्च शब्दः प्रथमा विभक्तिः एकवचनं। तब भगवता विशेषणं नारायणेन विशेष्यः प्रेषितः विशेषणं क्रौञ्चः विशेष्यः। तब भगवान नारायण के द्वारा क्रौञ्च पक्षी भेजा गया। आगतमात्र एव स मंडूकान् एकैकशः विदार्य अत्तुं प्रावर्तत। आगतमात्रः अकारान्तः पुल्लिंगः आगतमात्र शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं मंडूकान् अकारान्तः पुल्लिंगः मंडूक शब्दः द्वितीया विभक्तिः बहुवचनम् एकैकशः अव्ययः विदार्य अव्ययः अत्तुम् अव्ययः प्रावर्तत प्रपूर्वक वृतुवर्तने धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। वह आते ही एक एक करके मेंढकों को मारकर खाना प्रारंभ किया। प्रत्यहं सो भक्षयत बहून् मंडूकान्। प्रत्यहं अव्ययः
सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनम् अभक्षयत् भक्ष अदने धातुः लङ् लकार प्रथमपुरुषः एकवचनं बहून् उकारान्तः पुल्लिङ्गः बहुशब्दः द्वितीया विभक्तिः बहुवचनं मण्डूकान् अकारान्तः पुल्लिङ्गः मण्डूकशब्दः द्वितीया विभक्तिः बहुवचनं बहून् विशेषणं मण्डूकान् विशेष्यः। वह प्रतिदिन बहुत सारे मेंढकों को खाया। अचिरात तेन आलोडितः अखिलः असौ तडागः। अचिरात अव्ययः तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनम् आलोडितः अकारान्तः पुल्लिङ्गः आलोडितशब्दः प्रथमा विभक्तिः एकवचनम् अखिलः अकारान्तः पुल्लिङ्गः अखिलशब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिंग अधशब्दः प्रथमा विभक्तिः एकवचनं तडागः अकारान्तः पुल्लिङ्गः तडागशब्दः प्रथमा विभक्तिः एकवचनम् आलोडितः अखिलः असौ विशेषणानि तडागः विशेष्यः। शीघ्र ही उसके द्वारा वह सारा तालाब साफ कर दिया गया। तम स्वकुलनाशम असहमानास्ते भेकाः पुनश्च प्रार्थितवन्तो देवदेवं श्रीकेशवम्। तम सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं स्वकुलनाशम अकारान्तः पुल्लिङ्गः स्वकुलनाशशब्दः द्वितीया विभक्तिः एकवचनम् असहमानाः अकारान्तः पुल्लिङ्गः असहमानशब्दः प्रथमा विभक्तिः बहुवचनं ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं भेकाः अकारान्तः पुल्लिङ्गः भेकशब्दः प्रथमा विभक्तिः बहुवचनं पुनः अव्ययः च अव्ययः प्रार्थितवन्तः तकारान्तः पुल्लिङ्गः प्रार्थितवत् शब्दः प्रथमा विभक्तिः बहुवचनं देवदेवम् अकारान्तः पुल्लिङ्गः देवदेवशब्दः द्वितीया विभक्तिः एकवचनं श्रीकेशवम् अकारान्तः पुल्लिङ्गः श्रीकेशवशब्दः द्वितीया विभक्तिः एकवचनं तं विशेषणं स्वकुलनाशं विशेष्यः। सहमानाः असहमानाः ते विशेषणे भेकाः विशेष्यः। देवदेवं विशेषणं श्रीकेशवं विशेष्यः। स्वस्य कुलं स्वकुलं स्वकुलस्य स्वकुलं नाशयति इति स्वकुलनाशः तं स्वकुलनाशं देवानां देवः देवदेवः तं देवदेवम् उस अपने कुल को नाश करने वाले को सहन नहीं करते हुए वे मेंढक फिर देवों के देव विष्णु से प्रार्थना किए। अयि भगवन् नाशयति असौ क्रौञ्चः अस्माकं कुलम्। अयि अव्ययः भगवन् तकारान्तः पुल्लिङ्गः भगवत् शब्दः संबोधन प्रथमा विभक्तिः एकवचनं नाशयति णश अदर्शने धातुः लट् लकार प्रथमपुरुषः एकवचनम् असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं क्रौञ्चः अकारान्तः पुल्लिङ्गः क्रौञ्च शब्दः प्रथमा विभक्तिः एकवचनम् अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं कुलम् अकारान्तः नपुंसकलिङ्ग कुलशब्दः द्वितीया विभक्तिः एकवचनम् असौ विशेषणं क्रौञ्चः विशेष्यः। हे भगवान वह क्रौञ्च हमारे कुल का नाश करता है। इतो अन्यः कश्चन राजा प्रेष्यताम् इति इतः अव्ययः अन्यः सर्वनाम पुल्लिंग अन्यत् शब्दः प्रथमा विभक्तिः एकवचनं कश्चन अव्ययः राजा नकारान्तः पुल्लिङ्गः राजन् शब्दः प्रथमा विभक्तिः एकवचनं प्रेष्यतां प्रेश्रीगतौ धातुः लोट् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः। इससे दूसरा कोई राजा भेजो ऐसा। तदाकर्ण्य न किंचित प्रतिवचनम दत्तम भगवता विष्णुना। तत् सर्वनाम नपुंसकलिंग तत्शब्दः द्वितीया विभक्तिः एकवचनम् आकर्ण्य अव्ययः न अव्ययः किंचित अव्ययः प्रतिवचनम् अकारान्तः नपुंसकलिंग प्रतिवचन शब्दः प्रथमा विभक्तिः एकवचनं दत्तम् अकारान्तः नपुंसकलिंग दत्तशब्दः प्रथमा विभक्तिः एकवचनं भगवता तकारान्तः पुल्लिङ्गः भगवत् शब्दः तृतीया विभक्तिः एकवचनं विष्णुना उकारान्तः पुल्लिङ्गः विष्णुशब्दः तृतीया विभक्तिः एकवचनम्। उसको सुनकर भगवान विष्णु के द्वारा कोई भी प्रतिवचन नहीं दिया गया। इति विंशः पाठः।